अथ पितर्तुष्टिकारकपितृस्तोत्रं श्रीगणेशाय नमः ॐ अर्चितानां अमूर्तानां पितॄणां दिप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षिणां तथान्येषां तान् ता नमस्यामि कामदान् मन्वादिनां मुनिन्द्राणां सूर्याश्चन्द्रमसोस्तथा तान् नमस्यामि हं सर्वान् पितृनप्सु ददावपि नक्षत्राणां ग्रहाणां च वायुवग्नोर्नवसस्तथा द्यावापृथिभोश्च तथा नमस्यामि कृताञ्जलिः देवर्षिणां जनिस्तुश्च सर्वलोक नमस्कृतान् अक्षय्यस्य सदा दातृन् नमस्तेऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वायम्भुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमधारान् पितृवर्णान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पीतरं जगतामहम् अग्निरूपां नमस्यामि पितृणहम् अग्निं सोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्यो अखिलेभ्यो योगिभ्यः पितृभ्यो युतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वधाभुजः इति पितर्तुष्टिकारकपितृस्तोत्रम्